नमो वः। अद्य अहं यजुर्वेदस्य प्रथमत्रयाणाम् अध्यायानाम् उच्चारणं करोमि। ओम ईशेतोर्जे त्वा वायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वम् अग्न्या इन्द्राय भागं प्रजावतीरनमी वायक्ष्मामावस्तेनैशतमाघशंसो ध्रुवास्मिन् गोपतौ स्यात् भवेर्यजमानस्य पशून् पाहि वसुः पवित्रमसि द्यौरसि पृथिव्यसि मातरश्विनो घर्मोऽसि विश्वधासि परमेण धाम्ना द्रिमस्महार्मा ते यज्ञपतिर्भाषित् वसुः पवित्रमसि शतधारं वसुः पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनातु वसुः पवित्रेण शतधारेण सुप्पा कामधुक्षः सा विश्वायुः सा विश्वकर्म सा विश्वधायाः इन्द्रस्य भागं सोमेनाथरश्मि विष्णो हव्यं रक्ष अग्ने व्रतपतिव्रतं चरिष्यामि तच्छकेयं तन्मे राथिताम् इदमहमनृता सत्यमुपैमि कस्तौयुनक्ति सत्त्वयुनक्ति कस्मै तौयुनक्ति तस्मै तौयुनक्ति कर्मणे मां वेशाय मां प्रत्युष्टं रक्षः प्रत्युष्टारातयो निष्ठप्तं रक्षो निष्ठप्तारातयः उर्वन्तरिक्षमन्वेमि धूरसि धूर्व धूर्वन्तं धूर्व तं यस्मान् धूर्वति तं धूर्व यं वयं धूर्वामः देवानामस्मि वणितमं सस्नितमं पप्रितमं जुष्टतमं देवहूतमम् अवृतमसि हविर्धानं त्रिमस्म महार्मा ते यज्ञपतिर्भाषित् विश्वसक्रमतामुरुवातयापहतं रक्षो यच्छन्तां पञ्च देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पुष्णहस्ताभ्याम् अग्नये जुष्टं गृह्णामि अग्नशोमाभ्यां त्वा जुष्टं गृह्णामि भूताय त्वा नारातये स्वराभिविखेशं गृह्णन्तां दुर्यः पृथिव्याम् उर्वन्तरिक्षमुन्वेमि पृथिव्यासनाभाव साधयामि दित्योपस्थयग्नेहव्यं रक्ष पवित्रेस्थो वैष्णवयो सवितुर्वः प्रसवा उत्पुन्नाम्य छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः देवीरापो अग्रिगुवो अग्रेपूवो अग्रैमं यज्ञनयताग्रे यज्ञपतिं सुधातु यज्ञपतिं देवैवं युष्माइन्दुर्वृणीता वृत्रतु ये यूयमिदं वृणीध्वं वृत्रतुर्ये प्रोक्षितास्थ अग्नये त्वाजुष्टं प्रोक्षामि अग्निशोमाभ्यां त्वाजुष्टं प्रोक्षामि दैव्याय कर्मणे शुद्धध्वं देवयज्ञाय यदोशुद्धः पराजग्नोरितं वस्तछुन्दामि शर्मास्य अवधूतं रक्ष अवधूतारातयो दित्यास्तगसि प्रतित्वादितिर्वेत्तु अत्रिरसि वानस्पत्योग्रावासि पृथुबुध्नः प्रतित्वादितस्तग्वेत्तु अग्नेस्तनुरसि वाचो विसर्जनं देववीतये त्वगृह्णामि बृहद्गावासि वानस्पत्यः सैदं देवेभ्यो हविः शमीश्वर सुशमिशमीश्वर हविष्कृतैः हविष्कृतैः कुक्कुटोऽसि मधुजीवैषो मूर्जमावत त्वया वयं सङ्घातं ज्येष्मा वर्षवृद्धमसि प्रतित्वा वर्षवृद्धं वेत्तु परापूतं रक्षः परापूतारातयो अपहतं रक्षो वायवो विविनक्तु देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु अच्छिद्रेण पाणिना दृष्टिरस्य पाग्ने अग्निमामादं जहि निष्क्रव्यादं सेधा देवेजं वः ध्रुवमसि पृथिवीं द्रुमब्रह्मवणि त्वाक्षत्रवणि सजातवनि पतधामि भ्रातृवसैवधाय अग्ने ब्रह्म कृप्निष्वधरुणमस्यन्तरिक्षं द्रुमब्रह्मवणि त्वाक्षत्रवणि सजातवनि पतधामि भ्रातृवसैवधाय धर्त्रमसि दिवं द्रुमब्रह्मवणि त्वाक्षत्रवणि सजातवनि पतधामि भ्रातृवसैवधाय विश्वाभ्यस्त्वशाभ्य उपदधामि चितस्तोर्ध्वा चित्तभृगुणामङ्गिरसां तपसा तपेत्वं शर्मास्यवधूतं रक्ष अवधूतारातयो तत्यास्तगसि प्रतित्वादितिर्वेत्तु धिषणासि पर्वती प्रतित्वादितस्तग्वेत्तु दिवः स्कम्भनिरसि धिषणासि पार्वतेयी प्रतित्वा पर्वती वेत्तु धान्यमसि धिनुहि देवान् प्राणाय त्वद्वानाय त्वव्यानाय दीर्घामनुप्रसिद्धिमायुषे धाम देवो वः सवितः हिरण्यपाणिः प्रतिगृह्णात्वा छिद्रेण पाणिना चक्षुषे त्वा महीनां पयोसि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पुष्णहस्ताभ्यां संवपामि समाप ओषधीभिः समोषधयो रसेन संरेवतिर्जगतीभिः प्रचितां सम्मधुमतिर्मधुमतिभिः प्रचितां जनयत्यायतो संयोमिदम् अग्नेरिदमग्निशोमयोरिषे त्वा घर्मोऽसु विश्वायुरुप्रथरुप्रथसुरु ते यज्ञपतिः प्रथतामग्निषे त्वचम्मा हिंसिते वस्ता सविता श्रवयतु वर्षस्य दिनाङ्के मा भेर्मा समिक्था अथ मेरुयज्ञो अथ मेरुयज्ञमानस्य प्रजा भूयात् त्रिताय त्वादिताय त्वैकतायता देवस्य त्वा सवितुः प्रसवैश्विनोर्बाहुभ्यां पुष्णहस्ताभ्याम् आतते ध्वरकृतं देवेभ्यः इन्द्रस्य बाहुरसि दक्षिणः सहस्रभीष्टिः शततेजा वायुरसि तग्मतेजा द्विशतो वधः पृथिवी देवयजन्योषधास्ते मूलं माहिंसिचं व्रजं गच्छगोष्ठानं वर्षतु ते द्यौर्वधान देवसवितः परमस्यां पृथिव्यां शतेन पाशायस्मान् द्वैष्टियं च वयं दुष्मस्तमतो मम अपाररूं पृथिव्याय देवयजनात् विध्यासं व्रजं गच्छगोष्ठानं वर्षतु ते द्यौर्वधान देवसवितः परमस्यां
पृथिव्यां शतेन पाशायोऽस्मान्द्रियं च वयं दुष्मस्तमतो ममोक् अररो दिवमापप्तो द्रप्ससे द्यामस्कन्वजं गच्छ घोषाणं वर्षतु ते द्योर्वधानदेव सवितः परमस्यां पृथिव्यां शतेन पाशायोऽस्मान्द्रियं च वयं दुष्मस्तमतो ममोक् गायत्रेण त्वा छन्दसा परिगृह्णामि त्रष्टुभेन त्वा छन्दसा परिगृह्णामि जागतेन त्वा छन्दसा परिगृह्णामि सूक्ष्मा चासि शिवा चासि स्योना चासि सुषदा चासि ऊर्जस्वती चासि पयस्वती च पुराक्रूरस्य विसर्पो विरक्षिणो ददाय पृथिवीं जीवदानुं यमरयश्चन्द्रमसि स्वधाभिस्तामोधीरासु अनुदिश्यन्ते प्रोक्षणीरासादय दृढतो वधोऽसि प्रत्युष्टं रक्षा प्रत्युष्टारातयो निष्ठत्तंक्षनिष्ठत्तारातयः अनिशितोऽसि सपत्नक्षिद्वाजिनं त्ववाजिध्याय्य सम्मार्जमि प्रत्युष्टं रक्षा प्रत्युष्टारातयो निष्ठत्तंक्षनिष्ठत्तारातयः अनिशितासि सपत्नक्षिद्वाजिनीं त्ववाजिध्याय्य सम्मार्जमि आदित्यैरास्नासि विष्णो वैश्वोऽस्यूर्जे त्वादत्थेन त्वा चक्षुषा वपश्यामि अग्निर्जिह्वासि सुहृदेवेभ्यो धाम्नि धाम्नि मे भव यजुषे यजुषे सवितुः प्रसव उत्पुनाम्य छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः सवितुर्वः प्रसव उत्पुनाम्य छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तेजोऽसि शुक्रमसि अमृतमसि धामनामासि प्रियं देवानामनधृष्टं देवयजनमसि कृष्णस्य खरेष्टग्नये त्वाजुष्टं प्रोक्षामि वेदिरसि बहिषे त्वाजुष्टां प्रोक्षामि बहिरसि सुखस्ताजुष्टं प्रोक्षामि आदित्यविन्दनमसि विष्णुः स्तूपोऽस्यूर्णं रजसं त्वास्तृणामि स्वास्थं देवेभ्यो भुवपतये स्वाहा भुवनपतये स्वाहा भूतानां पतये स्वाहा गन्धर्वस्ता विश्वावसुः परिदधातु विश्वस्य अरिष्टाय यजमानस्य परिधिरस्यग्निर्डायितः इन्द्रस्य बाहुरसि दक्षिणो विश्वस्य अरिष्टाय यजमानस्य परिधिरस्यग्निर्डायितः मित्रवर्णोत्तरतः परिधत्तां ध्रुवेण धर्मणा विश्वस्य अरिष्टाय यजमानस्य परिधिरस्यग्निर्डायितः वीतिहोत्रं त्वाकवेद्युमन्तं समिधीमहि अग्नेभिहन्तमध्वरे समिदसि सुरस्ता पुरस्तात् पातु कस्याश्चिदभिशस्त्य सवितुर्बाहुस्थाणमृतसां त्वास्तृणामि स्वास्थं देवेभ्य आत्वा वसवो रुद्रादित्यः सदन्तु घृताच्यस्य जुहुर्नाम्ना सेदं प्रियेण धाम्ना प्रियं सदा आसीद घृताच्यस्य पितृन्नाम्ना सेदं प्रियेण धाम्ना प्रियं सदा आसीद घृताच्यस्य ध्रुवनाम्ना सेदं प्रियेण धाम्ना प्रियं सदा आसीद प्रियेण धाम्ना प्रियं सदा आसीद ध्रुवासदनृतस्य योनावता विष्णो पाहि पाहि यज्ञं पाहि यज्ञपतिं पाहि मां यज्ञन्यम् अग्ने वाजचिद्वाजं त्वा सरिषन्तं वाजचितं सम्मार्चमि नमो देवेभ्यः सदा पितृभ्यः स्वयमे मे भूयास्तम् अस्कन्नमध्य देवेभ्यः आज्यं सम्भ्रिया समङ्घ्रेण विष्णुमात्वक्रमिशं वसुमतिमग्ने ते छायामुपस्थेशं विष्णुस्थानमसित इन्द्रो वीर्यमकृणदुर्धोधर आस्थात् अग्ने वेर्होत्रं वेर्दूत्यमवतां त्वं द्याव पृथिवी अवतं द्याव पृथिवी सुष्टकृद्देवेभ्यः इन्द्र आज्येन हविषा भूत् स्वाहा संज्योतिषा ज्योतिः मयिदमिन्द्र इन्द्रियं दधात्वस्मान्द्रायो मखवानः सचन्ताम् अस्माकं स्वन्ताशीषः सत्यानः सन्त्वाशिषः उपहुता पृथ्वी मातोपमां पृथ्वी माता होयताम् अग्निराग्निध्रात् स्वाहा उपहुतो द्योष्पितोपमां द्योष्पिता होयताम् अग्निराग्निध्रात् स्वाहा देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णहस्ताभ्यां प्रतिगृह्णामि अग्निस्त्वास्येन प्राश्नामि एतन्मे देव सवितर्यज्ञं प्राहुर्बृहस्पतये ब्रह्मणे तेन यज्ञमव तेन यज्ञपतिं तेन मामव मनोज्योतिर्जुष्टामाज्यस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञं समिमं दधातु विश्वे देवा सह्यमादयन्ताम् ॐ प्रतिष्ठ एषा ते अग्ने समित्तया वर्धस्व चाचप्यायस्व वर्धिषीमहि च वयमा च व्यासिषीमहि अग्ने वाजचिद्वाजं वा सश्रीवांसं वाजजितं सम्मार्जमि अग्निशोमयोरुच्चितिमनुजेशं वाजस्य मा प्रसवेन प्रोहामि अग्निशोमोत्तमपनुदतां योऽस्मान्द्रियं च वयं दुष्मो वाजस्यैनं प्रसवेन पोहामि इन्द्रयाग्न्योरुच्चितिमनुजेशं वाजस्यैनं प्रसवेन प्रोहामि इन्द्रयाग्नितमपनुदतां योऽस्मान्द्रियं च वयं दुष्मो वाजस्यैनं प्रसवेन पोहामि वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा संजानथा द्यावा पृथिवी पित्रावरुणा वृष्ट्यावतां व्यन्तु व्यक्तं विहानामृतां पृषतिर्गच्छावशा कृष्णैर्भूत्वा दिवं गच्छ ततो नो वृष्टिमावह यं परिधिं परिधत्ताग्नेदेव प्रणिभिर्गुह्यमानः तं त एतमनुजोषं भराम्येषा नेत्वदपचेत याता अग्नेः प्रियं पाथोपीतं संस्रवभागस्थेषा बृहन्तः प्रस्तरेषा परिधेयाश्च देवाः इमं वाचमपि विश्वे गणन्ता आस्यादस्मिन् बहिषीमाधयध्वं स्वाहा वाट् घृताच्यस्थो धूर्योपादं सुम्ने स्थः सुम्ने मिथतं यजनं नमश्चात उपयज्ञस्य शिवे सन्तिष्ठस्व सुष्टाकृते सन्तिष्ठस्व अग्ने दप्ताय शीतमं पाहि मादित्योः पाहि प्रसिद्ध्याय पाहि दुष्टाय पाहि दुरत्मनाय
दुरद्मन्याः ईशं नः पितुं कृणु सुषदा योनौ स्वाहा वारग्नये संवेशपतये स्वाहा सरस्वत्या यशो भगिन्याय स्वाहा वेदोऽसि येन त्वं देव वेददेवेभ्यो विदो भवस्तेन मह्यं वेद भूयः देवा गातुमितो गातुं विद्वा गातुमितो मनःसस्पत इमं देव यज्ञं स्वाहा वातिधा संवरिरन्तां हविषा कृतेन समादित्य वसुभिः सम्मरुद्भिः समिन्द्रो विश्वदेवेभिरन्तां दिव्यं नभो गच्छतु यत् स्वाहा कस्त्वा विमुञ्चति सत्त्वा विमुञ्चति कस्मै त्वा विमुञ्चति तस्मै त्वा विमुञ्चति पोषाय रक्षसा भागोऽसि संवर्चसा पयसा च सं तनुभिरगन्महि मनसा सं शिवेन त्वष्टा सुदत्रो विदधातु रायणमाशो तन्वो यद्विलिष्टम् दिव्य विष्णुर्व्यक्रंस्था जागतेन छन्दसा ततो निर्भक्तो यस्मान्द्वश्रियं च वयं दृश्मो अन्तरिक्ष विष्णुर्व्यक्रंस्था त्रष्टुभेन छन्दसा ततो निर्भक्तो यस्मान्द्वश्रियं च वयं दृश्मः पृथिव्यां विष्णुर्व्यक्रंस्था गायत्रेण छन्दसा ततो निर्भक्तो यस्मान्द्वश्रियं च वयं दृश्मो अस्मादन्नाद् अस्या प्रतिष्ठाया गन्मः स्वः सं ज्योतिषा भूम स्वयंभूरसि श्रेष्ठो रश्मिर्वर्चोदा असि वर्चो में देहि सोडेसा अमृतम अन्वावर्ते स्वयंभूरसि श्रेष्ठो रश्मिर्वर्चोदा असि वर्चो में देहि सोडेसा अमृतम अन्वावर्ते अग्ने गृहपते सुगृहपतिस्त्वया अग्नेहं गृहपतिना भूयासं सुगृहपतिस्त्वं मया अग्ने गृहपतिना भूयाः अस्थूरिणो गार्हपत्यानि सन्तु शतमिमः सूर्यसा अमृतम् अन्वावर्ते अग्ने व्रतपते व्रतमचारिषं तदशकं तन्मे राधितम् अहं य एवास्मि सोऽस्मि अग्नये कव्यवाहनाय स्वाहा सोमाय पितृमते स्वाहा अपहता असुरा रक्षांसि वेदिषदः ये रूपाणि प्रतिमुञ्चमानः असुरः सन्ता सदा चरन्ति परापुरो निपुरो भ्रान्त्य अग्निष्ठान् लोकात् प्रणुदात्यस्मात् अत्र पितरो माधयत्वं यथा भागम् अविशाय त्वम् अमिमदन्त पितरो यथा भागम् अविशायिषत नमो वः पितरो रसाय नमो वः पितरः शोषाय नमो वः पितरो जीवाय नमो वः पितरः स्वाध्याय्यै नमो वः पितरो घोराय नमो वः पितरो मन्यवे नमो वः पितरः पितरो नमो वः गृहान्नः पितरो दत्तः ततो वः पितरः दोष्मय तद्वः पितरो वासः आधत्तः पितरो गर्भं कुमारं पुष्करसृजम् आधत्तः पितरो गर्भं कुमारं पुष्करं सृजं यथेय पुरुषम् असत् ऊर्जं वहन्तीरामृतं घृतं पयः किलालं परिसृतं स्वधास्थात् तर्पयत मे पितॄन् समिधाग्निं दुवसते घृतैर्बोधयत आतिथिम् अस्मिन् हव्या जुहोतना सुसमिद्धाय शोचिष घृतं तीव्रं जुहोतना अग्नये जातवेदसे तन्त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्छोचा यविष्ठया उपत्वाग्ने हविष्मते घृताचि अन्तु हर्यत जुषस्व समिधो मम भूर्भुवः सौर्द्यौरिव भूम्ना पृथिवी ववायुर्मा तस्य अस्ते पृथिवी देवे अजनि पृष्ठ्याग्निमन्ना दमन्ना ध्यायधते आयं कः कृष्णिरक्रमी सदन मातरं च पुरः पितरं च प्रयं स्वः अन्तश्चरति रोचनास्य प्राणत प्राणिति व्याख्यन् महिषोदिमं त्रिंशद्धाम विराजति वाक्पतंगाय धीयते प्रतिवस्तरः द्युभिः अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यवर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा सजुर्देवेन सवित्रा सजुरात्रेन्द्रवत्याजुषाण अग्निर्वेतुः स्वाहा सजुर्देवेन सवित्रा सजुरुषसेन्द्रवत्याजुषाणः सूर्यवेतुः स्वाहा उपप्रणयन्तो अध्वरं मन्त्रं वोचे माग्नये आर्यस्म च शृण्वते अग्निर्मृतः दिवः ककुत्पते पृथिव्यायम् अपामृतांसि जिन्वति उभावामिन्द्राग्नि आहुवत्या उपाराधसः सहमादयध्याय उभादातारा विषां रयिणाम् उभावाजस्य सातये हुवेवाम् अग्ने योने ऋत्यो युतो जातो अरोचथा तम जागनग्न अरोहथा नो वर्धया रहीम अहमिह प्रथमो धायि धातृभिहृता यज्ष्ठो अध्वरेषु विद्यः यमप्तवानं प्रिगवो वीरुचुर्वणेषु चित्रं विभं विषे विषे अस्य प्रत्नामनो द्वितीयं शुक्रं दुद्रुहे अहरयः पयः सहस्रसामशिं तनुपाग्निसि तन्मं में देहि आयुर्दाग्नेसि आयुर्मे देहि वर्चोदा अग्नेसि वर्चो में देहि अग्ने यन्मे तन्मानं तन्मा अभृणा इंधन अस्त्वशतमिमः द्युमन्तं समिधीमहि वयस्वन्तो वयस्कृतं सहस्रन्तः सहस्कृतम् अग्ने सपत्न दम्बनम् अदत्तहासो अदाभ्यां चित्रावसो स्वस्ति में पारमाश्य संतमग्नेश्वरस्य वर्चसा गतः समिषाणां स्तेतेन संप्रियेण धाम्ना समहमायुषा संवर्चसा संप्रजया समरायस्पोषेण अग्निशीय अन्धास्थानो वो भक्ष्य महस्तमह वो भक्ष्य ऊर्जस्थोर्जम वो भक्ष्य रायस्पोषस्य रायस्पोषम वो भक्ष्य रेवती रमथो अस्मिन् योनास्मिन् गोष्ठ्यस्मिन् लोकेस्मिन् क्षयि इहैव स्तमापगात् संहितासि विश्वरूपी ऊर्जामाविश्य गौपत्येन उपत्वाग्ने दिवे दिवे दोषावस्त्रधिया वयं नमो भरन्त एमसि राजन्तं अध्वराणां गोपामृत्यस्य दिव्यं वर्धमानं सोयदमे सनः पितेव सुनवे अग्ने सुपायनुभवः सजस्वानः स्वस्तये अग्ने त्वं नो अन्तमोत त्राता शिवो भव वृद्ध्या वसुरग्निर्वसुश्रभा अच्छा नक्षिद्युमत्तमं रयिं दः
तन्त्वा शोचिष्ठा दिदिभ्यः सुम्नाय नूनं ये सखिभ्यः स नो बोधि श्रुति हवमूर्षणो घातः समस्मात् ईडा हे यदित हि काम्यत मयि वः कामधरणं भूयात् सोमानं सुरणं कृण्हि ब्रह्मणस्पते कक्षीवन्तं योषिजः योरेवान् यमी वः वसुवत्पुष्टिवर्धनः स नः शक्तु यस्तुरः मानः शंस अररुषो धूर्तिः प्रणं मर्त्यस्य रक्षाण ब्रह्मणस्पते महित्रिणामवस्तु मित्रस्य अर्यं नः दुराधर्षं वरुणस्य नहि तेषां वचना नाद्वेषु वारणेषु ईशेपुरघशं सह तेहि पुत्रास अदितेः प्रजीवसे मर्त्याय ज्योते अच्छन्ते अजरसं कदाचन स्तरीरसीनेन्द्र सर्षसि दाशुषे उपपन्नु मघवन् भूय इनु ते दानं देवस्य पृच्छते तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परिते दृढभुरथोऽस्मान् अश्नुतो विश्वतः येन रक्षति दाशुषः भूर्भुवः स्वः सुप्रजः प्रजाभिः सुवीरो विरः सुपोषा पोषः नरे प्रजा में पाहि शंस पशून् में पाहि अर्थय पितुं में पाहि आगन्म विश्ववेद समस्मभ्यां वसु वित्तमम् अग्ने सम्राडभिः द्युम्नमपि सहायच्छस्व अयमग्ने गृहपतिर्गार्हपत्य प्रजाया वसुत्तमः अग्ने गृहपत्यपि द्युम्नमपि सहायच्छस्व अयमग्निः पुरुषो रहिमान् पुष्टिवर्धनः अग्ने पुरुष्याभिद्युम्नमपि सहायच्छस्व गृहामा बिभीतमा वेपद्मम् ऊर्जं बिभ्रत एमसि ऊर्जं बिभ्रत्वः सुमनः सुमेधः गृहानैमि मनसा मोदमानः ईशामध्यदि प्रसवण्येषु सामनसो बहुः गृहानुपहवयामहे तेनो जानन्तु जानतः गृहानुपहवामहे तेनो जानन्तु जानतः उपहुत इह गाव उपहुत अजावयः अथवान्यस्य किलालो उपहुतो गृहेषु नः क्षेमाय वः शान्त्या प्रपत्ते शिवं शमं शम्युः शम्युः प्रखासिनो हवामहे मरुतश्च ऋषादसः कर्मेण सजोषसः यद्ग्रामे यदनन्ये यस्भायां यदिन्द्रिय यदेनश्च क्रीमा वयजं तदव यजामहे स्वाहा मोषूणा इन्द्रात्र पिसु देवरस्तिष्मादे शुष्मिन्नवयः महर्षित्यस्य मिठुषो यव्या हविष्मतो मरुतो वन्दते किहि अकर्म कर्म कर्म कृतः सह वाचामयो भुव देवेभ्यः कर्म कृत्वा स्तं प्रेत सचा भुव अथ निचुं पुनः निचेरुरसि निचुं पुनः अवदेवैर्देव कृतमेनो अयासि क्षमा मर्त्या मर्त्यकृतं पुरोडानो देवो ऋषस्पाहि पूर्णा दर्वी परापत सुपूर्णा पुनरापत वस्नेव वृक्णा वह ईशा मूर्जं शतकृतो देहि मे ददामि ते नी मे धेहि नी मे दधे निहारं च निहरासि मे निहारं निहराणि ते स्वाहा अक्षण्ण मी मदन्त ह्यव प्रियाधूषता अस्तोषता स्वभानवो विप्रा नमिष्ठया योजामति नुन्द्रते हरि सुसन्दृशं त्वा वयं भगवन् वन्दिषीमहि प्राणूनां बन्धुरस्तुतो यासि वशान् अनुयोजा नुन्द्रते हरि मनो न्वाहामहे नरशंसेन स्तोमेन पितॄणां च मन्मभिः आनयेतु मनः पुनः कृत्वे दक्षाय जीवसे जोक्च सूर्यं दृशे पुनर्नः पितरो मनो ददातु दैव्यो जनः जीवं रातं सचेमहि वयं सोमव्रते तव मनस्तनुषु बिभ्रत प्रजावन्तः सचेमहि एष ते रुद्रभागः स्वः स्वस्राम्बिकया तं जुषस्व स्वः एष रुद्रभागः आखुस्ते पशुः अवरुद्रमदि मह्यवः देवं त्रयम्बकं यथा नो वयसस्करद् यथा नः श्रेयसस्करद् यथा नो व्यवसायात् भेषजमसि भेषजं गवे अश्वाय पुरुषाय भेषजं सुखं मेषाय मेष्यं त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युर्मुक्ष्यमामृतात् त्रयम्बकं यजामहे सुगन्धिं पुष्पतिवेदनम् उर्वारुकमेव बन्धनादितो मुक्ष्यमामुतः एतत्ते रुद्रावसं तेन परो मूजवतोतिः अवतत धन्वा पिनाका वसः कृत्तिवास अहिंसन्धा शिवतिः त्रयायुषं जमदग्नेः कश्यपस्य त्रायुषं यद्देवेषु त्रायुषं तन्नो अस्तु त्रायुषं शिवसि नाम स्वधिभिस्ते पिता नमस्ते अस्तु मामा हिंसिः निवर्तयामि आयुषे शिवसि नाम स्वधिभिस्ते पिता नमस्ते अस्तु मामा हिंसिः निवर्तयामि आयुषे प्रजननाय रायस्पोषाय प्रजास्त्वाय सुवीर्याय इति यजुर्वेदस्य प्रथमत्रय अध्यायः।